श्री महालक्ष्मी स्तोत्रम् पुरंदर उवाच नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततम् महालक्ष्मी नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षधात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पद्यनिष्ठातृदेव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणा गेहे च गृहदेवता सुरभिः सागरे जाता दक्षिणायज्ञकामिनी अतिथिर्देवमाता त्वं कमला कमलालया स्वाहा त्वं च हविर्दाने गव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारगं जीवन्मृतं च विश्वं च शश्वत्सर्वं यया विना सर्वेषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनन्दानां शिशूनां शैशवे सजा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपदः मातृहीनस्तनान्धस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहं यावत्त्वया हीनो बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुलगनैः सह प्रणनामसाश्रुनेत्रो मूर्ध्रा चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे शत्रुः परिहारं सुरार्ते च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरं केशवाय ददौ लक्ष्मी सन्तुष्टा सुरसंसती ययुर्देवाश्च सन्तुष्टाः
swasvam sthanam cha narada devi yayau hare sthanam rishtakshiro dashayinaha yayadushchaiva swagriham brahma shano cha narada dattva shubhashisham tau cha devebhyah priti purvakam idam stotram mahapunyam trisandhyam yah pathen naraha kubera tulyas sabhavet raja rajeshwaro mahan panchalaksha jape naiva stotra siddhir bhavet rinam siddha stotram yadi pathet vasame gantu santatam mahasukhi cha rajendro bhavishyati na samshayah.